orders. अथ सप्तत्रिंशोऽध्याय श्रीमा भगवती द्वारा अपनी श्रेष्ठ भक्ति का वर्णन। श्री हिमालय उवाच स्वीयां भक्तिं वदस्माम्बा येन ज्ञानं सुखेन हि जायेत मनुजास्यास्य मदमास्य विरागिणः। श्रीदेवी उवाच मार्गस्त्रयो मे विख्याता मोक्ष प्राप्तो नगाधिपा कर्मयोगो ज्ञानयोगो भक्तियोगश्च सत्तमा त्रयाणाम् अप्ययम् योगः कर्तुम् शक्योऽस्ति सर्वथा सुलभत्वान्मानसत्वाता कायचित्त्याद्यपीडनात् गुणभेदान्मनुष्याणाम् सा भक्तीति विधामता परपीडाम् समुद्दिश्य दम्भम् कृत्वा पुरस्सरम् मात्सर्यक्रोधयुक्तो या तस्य भक्ते स्तुतामसि परपीडादिरहितस्व कल्याणार्थमेव च नित्यं सकामो हृदयं यशोर्धी भोगलोलुपः तत्तत्फलसमावाप्ते मामुपास्तीति भक्तितः वेदबुद्ध्यातु मां स्वस्मत् अन्यां जानाति पामरः तस्य भक्ति समाख्याता नगाधिपातु राजसे परमेशार्पणं कर्म पापसञ्चालनाय च वेदोक्त्वादवश्यं तत् कर्तव्यं तु मया निशम् इति निश्चितबुद्धिस्तो भेदबुद्धिम् उपासितः करोति प्रीतये कर्म भक्ते सानगसात्विके परभक्ते प्रापिकेयम् वेदबुद्ध्यावलम्बनात् पूर्व प्रोक्तो युवे भक्ति न परप्राप्तिके मते अधुना परभक्तिं तु प्रोच्यमानं विबोध मे मद्गुणश्रवणं नित्यं मम नामानुकीर्तनं कल्याणगुणरत्नानां मकाराय मयि स्थिरं चेतसो वर्तनं चैव तेलधारा समं तदा हेतुस्तु तत्र को वापि न कदाचित् भवेदपि समीप्या शास्ति सायुज्या सालोक्यानां च चेषणा मत्सैवातोऽधिकं किञ्चिन् नैव जानाति कर्हि चेत् सेव्य सेवकताभावात् तत्र मोक्षं न वाञ्छति परानुरक्तमामेव चिन्तयेद्यो यतन्द्रितः स्वाभेदेनैव मां नित्यं जानाति न विभेदतः मद्रूपत्वेन जीवानां चिन्तनं कुरुते तु यः यथा स्वस्यात्मने प्रीति तथैव च परात्मने चैतन्यस्य समानत्वान् न भेदं कुरुते तु यः सर्वत्र वर्तमानानां सर्वरूपां च सर्वदा नमते यजते चैव चाण्डालान्तमीश्वरः न कुत्रापि द्रोः बुद्धिं कुरुते वेदवर्जनात् मतस्था दर्शने श्रद्धा मद्भक्त दर्शने तथा मत्शास्त्र श्रवणे श्रद्धा मन्त्रतन्त्रादिषु प्रभु मयि प्रेमा कुलमते रोमाञ्चित तनो सदा प्रेमाश्रो जलपूर्णाख्या कण्ठगद्गदनीश्वनः अनन्येनेव भावेन पूजयेद्यो नगाधिपा मामीश्वरीं जगद्योनिं सर्वकारणकारणं व्रतानि मम दिव्यानि नित्यनैमित्तकान्यपि नित्यं या कुरुते भक्त्या वित्तसाध्या विवर्जितः मदोत्सवदिदीक्षा च मदोत्सवकृतिस्तथा जायते यस्य नियतं स्वभावादेव भूधर उच्चैकायश्च नामानि ममेवा खलु नृत्यते अहङ्कारादिरहितो
देह तादात्म्य वर्जितः प्रारब्धेन यथावच्च क्रियते तत्तथा भवेत् न मे चिन्तास्ति तत्तापि देह संरक्षणादिषु इति भक्तिस्तु या प्रोक्ता परभक्तिस्तु सा स्मृता यस्यां ते व्यक्तिरिक्तं तु न किञ्चिदपि भाव्यते इत्थं जाता परा भक्ति यस्य भूधर तत्त्वतः तदेव यस्य चिन्मात्रे मद्रूपे विलयो भवेत् भक्तेस्तु यपरा काष्ठा सेव ज्ञानं प्रकीर्तितं वैरागस्य च सीमासा ज्ञाने तदुभयं यतः भक्तो कृतायां यस्यापि प्रारब्ध ततो नगः न जायते मम ज्ञानं मणिद्वीपं स गच्छति तत्र गत्वाखिलान् भोगान् अनिच्छन्नपि चर्चते तदन्ते मम तिद्रूपम् ज्ञानं सम्यभवेन्नग तेन मुक्त्वा सदेव स्यात् ज्ञानन्मुक्तेन्न चान्यथा इहैव यस्य ज्ञानं स्यात् धृतगत्प्रत्यगात्मनः मम संवित् परतो नः तस्य प्राणा व्रजन्ति नः ब्रह्मेव सन्तदाप्नोति ब्रह्मेव ब्रह्मवेदयः कण्ठचामीकर समम् अज्ञानात्तु तिरोहितम् ज्ञानात् अज्ञाननाशेन लब्धमेव हि लभ्यते विदिता विदिता धन्या न गोत्तम वपुर्मम यथा दर्शे तदात्मनि यथा जले तथा पिस्त्रिलोके छाया तपो यथा स्वच्छो विवेको तत्त्वदेव हि मम लोके भवेत् ज्ञानम् वेतभावाविवर्जितम् यस्तु वैराग्यवानेव ज्ञानहीनो म्रियेत चेत् ब्रह्मलोके वसेन्नित्यम् यावद् कल्पम् तथापरम् शुचीनां श्रीमताङ्गेः भवेत् जने पुनः करोति साधनं पश्चात् ततो ज्ञानं हि जायते अनेक जन्म भीराजन् ज्ञानं स्यान्नेक जन्मना तथा सर्वप्रयत्नेन ज्ञानार्थं यत्नमाशयेत् नो चेन्महान् विनाशः स्यात् जन्ममेतत् दुर्लभं पुनः तच्चापि प्रथमे वर्णे वेद प्राप्तेश्च दुर्लभम् समाधिशतक सम्पत्ति योग सिद्धि तथैव च तथोत्तम गुरु प्राप्ति सर्वमेवात्र दुर्लभम् तथेन्द्रियाणां पटुता संस्कृतत्वं तनो तथा अनेक जन्म पुण्येष्टो मोक्षेच्छा जायते ततः साधने सफलेप्येवं जायमाने प्रियो नरः ज्ञानार्थं नैव यतते तस्य जन्म निरर्थकम् तस्माद्राजन् यथा सत्या ज्ञानार्थं यत्नमाश्रयेत् पदे पदे स्वमेधस्य फलमाप्नोति निश्चितम् कृतमिव पयसि निगूढम् भूते भूते च वसति विज्ञानम् सततं मन्थयितव्यम् मनसा मन्थान् भूतेन् ज्ञानं लब्ध्वा कृतार्थः स्यात् इति वेदान्त डिम्डिमः सर्वमुक्तं समासेन किं भूया श्रोतुमिच्छसि ॐ श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां सप्तमस्कन्धे देवी गीतायां भक्तिमहिमवर्णनं नाम सप्तत्रिंशोऽध्यायः सम्पूर्णम्।